झटिति प्रशमन पूर्वक दीर्घा युष्टि बल पुष्टि धन धान सुख सौमनस्य प्राप्ति कामः सांग श्री बाबा बघेल ग्राम देवता बाबा ग्राम देवता बाबा बघेल ठाकुर प्रीति कामः प्रीति कामः। इदं पयः स्नानम् ओम ग्राम देवता बाबा बोले ठाकुराय नमः। यो प्रसादी दान दियो। सर्वसुतबालो मणिबालकासिनः चेतः चेता चौर्मते रुद्राय पशुपतये कर्णायाम अवसारोद्रानगोरोपाः पादुञ्जाः समित्पोदकस्नानम् ओम ग्राम देवता बाबा बोले ठाकुराय नमः। ओम वशाः पवित्रमसि तदधारं वशाः पवित्रमसि सहस्रधारं महादेव स्वासविता पुनादवशोः पवित्रेण सदधारेण सुपाकामदुक्षा इदं वस्त्रोपवर्तम् ओम ग्राम देवता बाबा बघेल ठाकुराय नमः। वस्त्रान्तैर्वाचमनीयं अमितवाचमनीयं ओम ग्राम देवता बाबा बघेल ठाकुराय नमः। ओम नमः ज्ञानं दुरधरं दुरसादुखेमयः अगर पूरा अथी खाली एकटा लाइन बता दो सदन पूरा सदन। ग्राम देवता बाबा बघेल ठाकुराय नमः। ओम तू नहा के नहीं आ, तू नहा। देवता श्री बाबा बघेल ठाकुराय तुलसी पत्राणि ओम श्री ग्राम देवता बाबा बघेल ठाकुराय नमः। जल लियो नैवेद्य उत्सर्ग सब उत्सर्ग करू और पहले ओम परिवाराय रामदेवता बाबा बघेल ठाकुराय नमः। ओम चंद्रमा मनसो जातस्यो हसो जायता सोताय प्राणसंकारग्निजायता एष दीपः पानस्ते ग्रामदेवता बाबा बघेल ठाकुराय नमः। ओम नाभ्यासेनं तर्कं षड्सोभ्यः समवदतावधं भौमजः स्तोत्रार्थार्थान् एतानि फलानि मिष्टान्न पायस मोदकानि नैवेद्यानि श्री रामदेवता बाबा बघेल ठाकुराय नमः। धर्मात्मनियम ओम ग्रामदेवता श्री बाबा बघेल ठाकुराय नमः। ओम के ओम जलपुरखेन हल्का देवालय कदमसावसंतो जय महासतमे एतानि वेलालवंधने ग्रामदेवता श्री बाबा बघेल ठाकुराय नमः। धर्मात्मनियम बाबा बघेल ठाकुराय नमः। तमयाः बलमेया बलापुष्पाया पुत्रीमहे भद्रीपुत्तादानवं दत्तगं मदा फलेन फलितं सर्वं त्रैलोक्यं सचराचरं तस्मात् फलप्रदानेन पूर्णाः सन्तु मनोरथाः। इदमखिलं ग्रामदेवता बाबा बघेल ठाकुराय नमः। बाबा बघेल ठाकुराय नमः। ओम इदं पुष्पमाल्यं श्री बाबा बघेल ठाकुराय नमः। ओम यज्ञं तदेव तानि धर्माणि प्रमाणा सम्मादे अनागं महिमानास्तं तत्र साजाः सन्तिदेवाः एष पुष्पं मूलं ग्रामदेवता श्री बाबा बघेल ठाकुराय नमः। खाना खेते कोई माइक नहीं हो दोनों हाथ लगा दियो एक हाथ हम से दिया दिया मैं इनका सामने दिया दोनों बड़े ना। छेदी या सुजी बेटा कलाकार हुनका घरे पर बैसल रहता इम्हर होइत रहतै इनका 25 तारीख को बड़े घर पर एते पता नहीं। खाली ध्यान राखू जखन मोटरे साइकिल सुबह और बढ़िया बाबा के जगह कितना बन गेलै। भाई कोन बना के देखै छियै जल लगबै जल चंदन ओहू काट लो यहाँ तक। नागवल्ली।